Vivaha. The Vedic wedding is a Vedic Hindu religion. In the Vedic Hindu religion is a process of aligning the energy levels of a man and a woman so that they help each other fulfill the interests of others with joy, love and sacredness and move ahead in the path of spirituality and enlightenment. The way the Vedic wedding is conducted has a recorded history in the Vedic scriptures, which dates back to more than 10,000 years. The uniqueness of this ceremony is the vows of the marriage, which include being friendly with the other and help them fulfill the other's interests, are taken consciously with authenticity and integrity, invoking the cosmic masculine and feminine energies and keeping them as the witness. In this ceremony, the sacred wedding of the Hindu deities Devi Meenakshi and Lord Sundareshwara are reenacted to remember the union of the cosmic masculine and the feminine consciousness. The presence of the enlightened master Paramahamsa Nityananda creates the conscious ambience which supports the couple undergoing this process to fulfill the vows they take and experience fulfillment in their lives. The whole space where this unique, authentic, traditional Vedic Hindu ceremony is done will be instilled with high energy. This energy allows all of us who are witnessing this grand happening also to have a glimpse of the conscious shift in their beings and experience the richness of the time-tested Vedic Hindu religion revived by the rare living incarnation, His Holiness Paramahamsa Nityananda. Devi Meenakshi is an avatar of Goddess Parvati, the consort of who incarnated in the human body as a daughter of Pandya King Malayadwaja and his wife Kanchanamala, who ruled the Pandya kingdom from Madurai thousands of years ago. Earlier in the past, life of Kanchanamala, she had got a boon from Goddess Parvati herself to mother the latter. Goddess Parvati's boon came true when King Malayadwaja and his wife Kanchanamala performed the Putra Kameshti Yaga, the sacred fire ritual to have a progeny. During this yaga, Goddess Parvati emerged out of the sacred fire as a baby. The baby, to the royal couple's shock, had three breasts. When they were worried about that, at once an Akshariri Vak, a heavenly voice, was heard by them. The divine voice comforted them by telling that the baby is a divine girl and her third breast will vanish once the girl meets her fiancé. The gratified royal couple named the baby as Tadadagai, the one who emerged out of fire. The girl Tadadagai, being a heir to the royal throne, was meticulously trained in all the 64 arts explained in the scriptures. She excelled in each and every field, inclusive of the martial arts. During an auspicious time, Tadadagai's Pattabhishekam coronation as the queen of Pandya kingdom was performed. As the queen, when she had to prove her supremacy, power and courage, she travelled in all the 10 directions, inclusive of the Swarga and the Patala, and very easily defeated and conquered all the worlds. Finally, when she advanced towards Mount Kailash, she effortlessly defeated the Bhutaganas, the army of Lord Shiva. She even defeated the chief of the Bhutaganas, the Adhikara Nandi Deva, the divine bull vehicle of Lord Shiva, who stopped her from proceeding further. Her conquering of all the worlds is called the Digvijayam. This divine play of her is called the Digvijayam. Tadadagai finally headed towards Lord Shiva, who appeared with an intention to defeat him and conquer Kailash. The moment she set her eyes on Lord Shiva, her third breast
disappeared. Unable to fight further, she bowed her head down and realized that he was destined to be her husband. She surrendered and realized that he is the embodiment of enlightenment. By realizing this, she fell in love with him and realized that she was an incarnation of Devi Parvati. With this realization, the union of Shiva and Shakti happened, and she expressed the power to enlighten people just by her look. From then, she was known as Meenakshi, the one with the eyes like that of a fish. It is said that the fish hatch their eggs by just looking at their eggs. Just like that, Meenakshi was able to make people experience enlightenment just with the look of her eyes. Meenakshi came back to Madurai, and a grand wedding ceremony was arranged by the king. Lord Vishnu, who was a brother of Meenakshi, was supposed to preside the marriage and give away his sister in marriage to Lord Sundareshwara. This celestial marriage is called the Meenakshi Tirukalyanam. Meenakshi Tirukalyanam is the expression of the highest principle of union of Shiva and Shakti. We are again going to witness the divine marriage of Devi Meenakshi and Lord Sundareshwara as it happened thousands of years ago. We are all blessed to witness that same moment where all the gods and goddesses, all the devas and the devatas gathered in Madurai to witness the celestial wedding of Devi Meenakshi with Lord Sundareshwara. And with the blessings and the presence of our beloved master, Paramahamsa Nityananda, whom we fondly call as Swamiji, the same space, the same ambience, the same energy field is created here to make all of us have a deep and a complete completion with all our near and dear ones and with ourselves. I now request attention to all the deities on the stage. We have on the center Lord Nityanandeshwara as Lord Sundareshwara, the bridegroom of the marriage today, in the center of the stage, gracing beautifully in the Sarvalankara with a white dhoti. He is just ready as a bridegroom to get married. Now, to the right of Lord Sundareshwara is a deity of our beloved master Swamiji. To the left of Sundareshwara is the cosmic mother Devi Meenakshi. To the left of Swamiji's deity, we have Meenakshi, beautifully as a bride, ready to get married today. Next to Meenakshi, we have Lord Venkateshwara, who's here to give the bride in marriage to Lord Sundareshwara. One uniqueness of this marriage is the son of Lord Shiva and Parvati, Lord Subramanya, is also here to witness the wedding of his parents along with his consorts, Valli and Devasena. So we have Subramanya also gracing the stage with us to witness the marriage along with all of us. Let us now enter the celestial wedding of Devi Meenakshi with Lord Sundareshwara. We'll now be starting the official rituals for the marriage.
नमः पार्वती पदजे हर हर महादेव ओम श्री गुरुभ्यो नमः हरिः ओम ध्रुवं दे राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं दयिन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं पर्वतजिवा विचाचलैः इन्द्रजिवेह ध्रुवस्तिष्ठ यः राष्ट्रमुधारज अभितिष्ठप्रतन्यतः अधरे सन्धुसद्रवः सानो मन्त्रेषमूर्जन्दुहाना धेनुर्वागस्मानुपसुष्टुतेतु आरम्भमुहूर्तस्मुहूर्तोऽस्तुति भवन्तो महान्तो न गृह्णन्तु शुभमुहूर्तोऽस्तु सुप्रतिष्ठितमस्तु आगमार्थं तु देवानां गमनार्थं तु राक्षसां पुरुकण्डारवं तत्र देवताः आचम्य पवित्रं धृत्वा ऋद्ध्यास्म हव्यैर्नमसोपसद्य मित्रं देवं मित्रधेयन्नो अस्तु अनुराधा नविषा वर्धयन्तः धनञ्जीवेम शरदस्य वीराः गुरून् प्रार्थ्य गुरुब्रह्मा गुरुर्विष्णो गुरुर्देवो महेश्वरः परं ब्रह्म तस्मै श्रीगुरवे नमः गुरवे सर्वलोकानामिषदे भवरोगिणां निधजे सर्वविद्यानां दक्षिणामूर्तये नमः सद्गुरुदिव्यशरणारविन्दाभ्यां नमः शुक्लाम्बरधरं विष्णुं श्रीवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये संहितया प्राणानाजम्य ममोपादे समस्ते दुर्दिक्षयद्वारा श्रीपरमेश्वराज्ञया परमेश्वरप्रीत्यर्थं तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव गौरीपदे देङ्क्रियगुं स्मरामि करिष्यमाणस्य कर्मणः आदौ विघ्नेश्वरपूजां करिष्ये गणपतिपूजनं करिष्ये अक्षदानुत्तरतो निरस्य सकलीकृत्य सामान्यार्घ्यं संसाध्य सामान्यार्घ्यपात्रे गन्धपुष्प अक्षतैः अभ्यर्च्यात् गङ्गे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धुगावेरितीर्थेऽस्मिन् सन्निधिं कुरु तज्जलेन प्रणवेन सप्तधाभिमन्त्रि अस्रेण संरक्षकवचेनावङ्क्यमूलेन धेनुमुद्रां प्रतीकृत्य तज्जलेन पूजाद्रव्याणि स्वात्मानं च हरिद्रगणबिम्बं च अस्त्रेण संप्रोक्ष्यास्त्राद नमः गणपतिबिम्बमूले ॐ गां आनन्दभङ्गाय नमः ॐ गां धर्मगन्धाय नमः ॐ गां ज्ञाननालाय नमः ॐ गां वैराग्यकेसराय नमः ॐ गां ऐश्वर्यकन्यकाय नमः ॐ गां पद्माय नमः ॐ गां गणपत्यासनाय नमः ॐ गां गणपतिमूर्तये नमः शिवदनयवरिष्ठं सर्वकल्याणमूर्तिं परशुकमलहस्तं मूर्जितं मोदकेन अरुणकुसुममाला व्याळलम्बोधरन्तं मम हृदयनिवासं श्रीगणेशं नमामि गणपतये नमः विद्याधिहाय नमः गों नेत्रेभ्यो नमः गणपतिगं वामहे कपिं कपीनां ममश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदान् शृण्वन्नोदभिस्सेदसादनं गणपतये नमः मूलमन्त्रे नावाक्ष्या आवाहनादीपाशे अङ्कुशमुद्रान्तं प्रदर्श्य The priests are now performing the Vigneshwara Puja. In the Vedic tradition, Lord Ganapati is always worshipped first as a remover of obstacles and for the ritual to happen successfully. So we are now doing the Vigneshwara Puja. अदयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नपयामि स्नानानन्तरम् आचमनीयं समर्पयामि वस्त्रार्थम् उपवीतार्थम् आभरणार्थम् अक्षदान् समर्पयामि गन्धान्धारयामि गन्धसोपरि हरिद्रा कुङ्कुमं समर्पयामि गङ्गां समर्पयामि पुष्पैः पूजयामि गङ्गां सुमुगाय नमः गङ्गां एकदन्ताय नमः गङ्गां कपिलाय नमः गङ्गां गजकर्णकाय नमः गङ्गां लम्बोदराय नमः गङ्गां विकटाय नमः गङ्गां विघ्नराजाय नमः गङ्गां विनाशकाय नमः धूमकेतवे नमः ॐ गां गणाध्यक्षाय नमः ॐ पालचन्द्राय नमः ॐ गां गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ गां शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ गां स्कन्दपूर्वजाय नमः महागणपतये नमः नानाविध परिमलपत्र पुष्पार्चनं समर्प्य महागणपतये नमः धूपमाग्राप्य सद्रव्य समाजुक्त सुगन्ध सुमनोहरं सर्वदेवानां धूपोजं प्रतिगृह्यता साध्यं द्रवक्ति संयुक्तं वह्निनायोजितं मया मङ्गलं देवं त्रैलोक्यमिराहपहं नानप्रदोजं दीपः
धूपदीपानन्तरमाचमनं समर्प्य कदलीफलताम्बूलं निवेद्य अमृते अमृतोद्भवे अमृतवर्णे अमृतस्रोमणे अमृतं श्रावय श्रावय स्वाहा निवेद्यानन्तरमाचमनीयं समर्पयामि मङ्गलकर्पूरनीराजनं दृढयामि ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते स्थूलम्बोदराय जयगदन्ताय विघ्नविनाशने शुभद्वाजे श्रीवरदमूर्तये नमो नमः नीराजनानन्दमाधवनीयं समर्प्य गणपति मूलमन्त्रेण यावत्शक्तिर्जपयित्वा सिद्धिर्भवतु मे देव तत्प्रसादात् गुणेश्वरस्य वरदहस्ते समर्प्य प्रार्थ्य वक्रतुण्ड महागाजे सूर्यकोटि समप्रभा धनं गुरु मे देव सर्वकार्येषु सर्वदा सर्वदेवागतश्रेष्ठ विघ्नेश करणाधिकः गौरीपुत्र गणाध्यक्ष सर्व विघ्न निवारक अस्मिन् कर्मणि सर्वस्मिन् निर्विघ्नं कुरु सिद्धये ओं नमो देवदेवेश वल्लभाधिपते प्रभो मयारब्ध इदं कर्म निर्विघ्नाय प्रसीद मे मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलादरावदंशकं विनाशि लोकरक्षकं मुदाकरात् मोदकं सदा विमुक्तिसाधकं कलादरावदंशकं विनाशि लोकरक्षकं अनायकैकनायकं विनाशि देवदैत्यकं नधासुभासुनाशकं नमामि तं विनायकम् न तेतरातिभीकरं न वोति तार्कभास्वरं नमः सुरारिनिर्जरं न दाधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्धरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्चरं तरेधरोधरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिभाजनं सिरन्तनोतिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वनं प्रपञ्चनाथभीषणं धनञ्जयातिभूषणं कपोलधानवारणं भजे पुराणवारणं निधान्तकान्तिधन्तकान्तमन्तकान्तकात्मजम् अचिन्त्यरूपमन्त्रहीन अन्तराय हृदन्तरे निरन्तरं वसन्तमेव योगिन तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योन्वगं प्रजल्पदे प्रभादके हृदि स्मरं गणेश्वरम् अरोगतामदोषता सुसागितिं सुपुत्रता समायुतायुरट्टभूतिमध्युवैदि सोच्चिर समायुतायुरट्टभूतिमध्युवैदि सोच्चिरादि शिवारत्रिचित्रम्बलं तिलयम्बलम् कैतल निरय गणेयप्प मोडवल् पोरि कप्पिय करिमुगनडिपेणि कट्रिडुम्बडियवर् बुद्धिगेलुरैवव कर्पगमेण विनय कडितेगुं मत्तमुं मदियमुं वैत्तिडुम्मरन् मगन्मर् पोरुतिरल् पूय मदयानै मत्तल वजिरनै बुत्तमि पूदल्वनै मट्ट विळ्मलर् कोड् पणिवेणि மொத்தமிழடை வினை முற்படுகிரி தனில் முற்பட எழுதிய முதல் போனே முப்புறம் எரி செய்த சிவனுரை ரதமச்சது பொடி செய்த அதிதீரா அத்துயரது கொடு சுப்பிரமணி படும் அப்புணமதனிடயிபமாகி அக்குரமகளுடன சிறுமுருகனை அக்கணமனமருள் பெருமாளே அக்கணமனமருள் பெருமாளே அக்கணமனமருள் பெருமாளே அருள் தாராய் ஓம் வஜ்ரபாணி வந்திதம் சூலபாணி நந்தனம் வஜ்ரபாணி வந்திதம் சூலபாணி நந்தனம்
दंतपाणि पूर्वजं दंतपाणि माश्रये दंतपाणि पूर्वजं दंतपाणि माश्रये अपांपते वर्षितं वायुपति वीजितं अपांपते वर्षितं वायुपति वीजितं पशुपति हास्यकं गणपति नाट्यकं पशुपति हास्यकं गणपति नाट्यकं आकुवाहनं हासपूरकं आकुवाहनं हासपूरकं विघ्ननायकं चिन्तयाम्यहं विघ्ननायकं चिन्तयाम्यहं वज्रपाणिवन्दितं शूलपाणिनन्दनं दन्तपाणिपूर्वजं दन्तपाणिमाश्रये अपांपते वर्षितं वायुपति वीजितं पशुपति हास्यकं गणपति नाट्यकं आकुवाहनं हासपूरकं विघ्ननायकं चिन्तयाम्यहं बालगणपतिं जय तरुणगणपतिं बालगणपतिं जय तरुणगणपतिं भक्तगणपतिं जय वीरगणपतिं भक्तगणपतिं जय वीरगणपतिं क्षिप्रगणपतिं जय रक्तगणपतिं क्षिप्रगणपतिं जय रक्तगणपतिं सिद्धिगणपतिं जय बुद्धिगणपतिं सिद्धिगणपतिं जय बुद्धिगणपतिं आकुवाहनं हासपूरकं आकुवाहनं हासपूरकं विघ्ननायकं चिन्तयाम्यहं विघ्ननायकं चिन्तयाम्यहं विघ्ननायकं चिन्तयाम्यहं वक्रतुंड महाकाय सूर्यकोटि समप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सर्वविघ्न निवाराय सर्वकल्याण हेतवे पार्वतीवर्यपुत्राय गणेशाय नमो नमः विघ्नेश्वराय नमः एतत् प्रार्थनोपचार पुष्पाञ्जलिं समर्पयामि पुनः प्राणानायं च नमो पार्थे समस्ते द्रुतक्षयद्वारा श्री परमेश्वराज्ञया परमेश्वर प्रीत्यर्थं शुभाभ्यां नमः शुभे शोभणे मुहूर्ते अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे सगाब्दे अस्मिन् वर्तमाने व्यवहारिके प्रभवादि षष्टिसंवत्सराणां मध्ये मन्मथनामसंवत्सरे उत्तराजने शिशिरऋतौ मीनमासे कृष्णपक्षे चतुर्थ्यां शुभतिथौ वासराः वासरस्तु भानुवासरयुक्तायां विशाखानक्षत्रसंयुक्तायां शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणे सद्गुणे सकले विशेषेण वसिष्ठायाम् अस्यां वर्तमानायां चतुर्थ्यां शुभतिथौ अस्य देवदेवस्य महादेवस्य अखिलांडकोटि ब्रह्मांडनाजगस्य सकलजगतां सृष्टिस्थिति संहार तिरोभव अनुग्रह पंचकृत्याख्य पराजन भूतस्य आतिमध्यांतरगितस्य अप्रमेय पराक्रमस्य वृषभादिरूढस्य अस्मिन् क्षेत्रे विराजमानस्य श्री नित्यानंदेश्वरी अंबिका समेत नित्यानंदेश्वर परशिव स्वामिनः परिपूर्ण अनुग्रहेण सर्वमंगल अवाप्त्यर्थं क्षेमस्थैर्य धैर्य वीर्य विजय आयुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध पुरुषार्थ फल सिद्ध्यर्थं गुरुवनुग्रह प्राप्त्यर्थं गुरुचरणारविन्दयोः अचञ्चला भक्तिसिद्ध्यर्थं समेषां आदिव्याधि निवृत्त्यर्थं समेषां सकुटुंबानां
पार्वती परमेश्वर वद प्रेम अभिवृद्ध्यर्थं यावज्जीवनं तत्प्रेम सिद्धिकर प्राप्त्यर्थं सर्वेषां सर्वाभेट सिद्ध्यर्थं श्री स्व गुरु गुरुमहावर्यानां नित्यानंद स्वामिनां पादारविन्दयोः अचंचला भक्ति सिद्ध्यर्थं गुरुप्रसादेन अचिला देव जीवन्मुक्ति प्राप्त्यर्थं विशेषतः अद्य दिने अनुष्ठीयमान मीनाक्षी सुंदरेश्वरयोः विवाहाख्य महामंगल कर्म आचार्य ऋत्विक्भिश्च वयं करिष्यामहे अक्षतानुत्तरतो निरस्य उपस्पृश्य यज्ञेन यज्ञमय चन्द देवाः तानि धर्माणि प्रथमान्यासन् ते हनागम महिमानस्य चन्दे यत्र पूर्वे साध्यास्य देवाः अग्नेश्वरं यथा सुखं यथा स्थानं प्रतिष्ठाप्य सामान्यार्घ जलेन वरुणकुम्भम् अस्त्रमन्त्रेण संप्रोक्ष्य ओं धर्म जनम ओं वैराग्य जनम ओं पद्मा जनम ओं मम वरुणासना जनम नागमारुद्रम भ्रष्टं रत्नौघ जदुविग्रहम् वरुणाजनम नेत्राभ्यां नमः हे नमो वरुणे बहुद्रटकुं समानाय प्रमोषी आवाहनाद मकर मुद्रांतं प्रदर्श्य स्नानानन्तरम् आचमणं समर्प्य आभरणार्थं समर्प्य अलङ्करणार्थे कुङ्कुमचूर्णं समर्प्य पुष्पमालिकां समर्प्य पुष्पैः सम्पूज्य ॐ मम वरुणाय नमः ॐ मम प्रजेदसे नमः स्वरूपिने नमः ॐ अपां पतदे नमः तीर्थराजाय नमः ॐ जलाधिपतये नमः ॐ मत्स्यमाधिपतये नमः ॐ मकरध्वजाय नमः ॐ मम वरुणाय नमः पुष्पाणि समर्प्य वरुणाय नमः धूपमाघ्राप्य दशद्रव्य समाजुक्त सुगंध सुमनोहरम् आग्रहेग सर्वदेवानां धूपोऽयं प्रतिग्रह्यता साध्यं त्रवक्ति संयुक्तं वणिना जोजदं मजा कलं दीपं त्रैलोक्यतिमिरापहम् स्राजनमागपचाजनं महाधीनमुद्रियां प्रतिकृत्य फलधाम्बूलादिकं कदलीफलं च निवेद्य पूगीफलसमाजुक्तं नागवल्लीदलैर्युतं कर्पूरजुन संयुक्तं ताम्बूलं प्रतिग्रह्यता ॐ जुम्भगाच विद्महे पादहस्ताच धीमहि तन्नो वरुण प्रचोदयात् वरुणाय नमः कर्पूरज्योतिः वरुणमूलमन्त्रेण यावत् शक्तिर्च भित्वा मन्त्रहीनं क्रियाहीनं भक्तिहीनं जलाधिपः उत्पूजितं मया देव परिपूर्णं ततस्तुते वरदहस्ते समर्पिके प्रार्थिके नमो नमस्ते स्फटिकप्रभाय सुश्वेतहाराज सुमङ्गलाय सुवासहस्ताय दशासनाय जलाधिनाथाय नमो नमस्ते नरेश्वराय नमो नमः यत् प्रार्थनोपचार पुष्पाञ्जलिं समर्पिके अस्मिन् जपकर्मणि सर्वेभ्यः शिवत्पदेभ्यो शिवाचार्यवर्गेभ्यो नमो नमः भवद्भिः अनुज्ञातः पुण्यं पुण्याहं वाचयिष्ये ॐ आपः ॐ गन्धाः ॐ सुमनसः ॐ अक्षतम् ॐ अन्वाहार्यः ॐ दक्षिणाः बहुदेयम् इदादे बहूर्ननुर्यज्ञने बृहस्पतिरुक्ता मदानि सगुंषि तद्विश्वे देवाः वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तम्मा देवा अवन्तु शोभाजी पितरो नु मदन्तु ॐ मनस्समाधीयताम् प्रसीदन्तु भवन्तः शान्तिः तुष्टिः पुष्टिः वृद्धिः अविघ्नम् आयुष्यम् अचलमैश्वर्यम् धनधान्यसमृद्धिः ओ ब्राह्मणेभ्यः शुभम् ऐशान्यां बहिर्देशे अर्टनिदर्शनम् आग्नेयां मित्पापं तत्प्रतिहतम् सर्वा सम्पदः सर्वशोभनम् शुभं कर्म पुण्यः कालो वाच्यताम् तद्वद्गुर्वीजोपवीशम् अथ नक्षत्रं नैति यत्र च गण्यं पश्येत् पुण्यः एव कुरुते पुण्याहं स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नो बृहस्पतिर्दधातु कर्मणे स्वस्ति मित्रं देव मित्रधेयन्नोऽस्तु शतं जीवेम सदसवीराः कर्मरध्यताम् अस्तु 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 श्रीमहादेव प्रकृतां प्रकृतां भगवान् श्रीमः महादेवः प्रतिग्राविन्नो अकारं जिष्णोरश्वस्य वाजनः मघाकरत्प्रणायोकुं श्रुतारुषते आपोष्टामय अभवस्थानमूर्जे दधाजन हिरणागचक्षसे यो वश्वदमोरसतस्य भाजयते हनः मातरः तस्मारङ्गमापभोज सक्षया यजन्मथ आपो जनकतासनः हिरण्यवर्णाश्रुतयः पावकायाणु दादः कस्य भोजास्विन्द्रः अग्नया गर्भं दधिरे विरूपास्थानः पशग्स्यो नाभवन्तो या सागुं राजा वरुणो याधिमध्ये सत्यानृते अवपश्यञ्जनानां मदश्रुतश्रुयो या पावकास्थानः पशग्स्यो नाभवन्तो
यासां देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोऽन्तन्ति शुक्रास्तानाः पश्यग्स्योना भवन्तु शिवे नमः चक्षुषा पश्यताप शिवया धनवोपस्पृशतत्वजं मे सर्वागुम् अग्निगुम् तत्पुरुषो हुमे भौम जिवर्चोपलमोजो निधत्त उपमानसु वर्जनाः पवित्रेण विचरुषुणिः यःपोदा सपुनादुमा पुनन्दुमा देवजनाः पुनन्दुमनबोधया पुनन्दु विश्व आजवः जातवेदः पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीद्यते अग्ने कृत्वा कृतोकुम्भ्रणो यत्ते पवित्रमर्चषि अग्ने विततमन्तर ब्रह्मदेन पुणीमहे वाव्याम् देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुणीमहे वैश्वदेवी पुनति देव्यागात् यस्य वह्वेस्तनभो विदवृटाः तजामदन्तस दमाज्येषु वयग्स्यामुपतजोरजीनाम् ज्वानरोरश्मिभिर्मापणातु वातप्राणेने शिरोमयो भूः या वा पृथिवीपयि सापयोभिः ऋतापरियज्ञे मा पुनीताम् सवितस्त्रिभिः वर्धटेर्देवमन्वभिः अग्ने दक्षैः पुनाहिमा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्मपुणीमहे यः पापमाणीरध्येति षड्विसंवृतकुम्भसं सर्वकुंसभूतमश्नाति स्वतितं मादृश्वना पापमाणीर्यो अध्येति षड्विसंवृतकुम्भसं तस्मै सरस्वतीदुहे क्षीरकं सर्पिर्मधूदकं पापमाणी सुसैनीः सुदुगाहि पयस्वतीः षड्विसंवृतोरसः ब्राह्मणेष्वतकं हितं पापमाणीर्दिशन्तुनः इमल्लोकमतो अमुं कामान् समर्थयन्तुनः देवीर्देवी समावृताः पावमाणी सुस्थैनीः सुदुगाहि कृतस्तुतः षड्विसंवृतोरसः ब्राह्मणेष्वतकं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्य पुनन्तु मा राजावत्यं पवित्रं शतोद्यामकं हिरण्मयं तेन ब्रह्मविदो वयं भूतं ब्रह्म पुणीमहे इन्द्रसु नेति सहमापुनातु सोमस्वस्त्यापुणसमीच्छा यमो राजा ब्रह्मणाभिपुनातु मा जातवेदामोर्जयन्त्यापुनातु भूर्भुवस्वः तच्छयो रावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वंजगातुभेदजं शर्णो असौ द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः वरुणाय नमः सकलाराधनैस्वर्चितम् तत्त्वायामि ब्रह्मणा मन्दमान सदासाः स्तयजमानो हविर्भिः अहे नमोनो वरुणेः बोधृटुकुं समानायुः प्रमोषीः ॐ वरुणाय स्वाहा परामुखार्घ्यं दत्त्वा हृदि संयोज्य वर्णकुम्भजलेन सर्वत्र प्रोक्ष्य प्राच्याहं त्रिदेवाः द्वितीयो मार्जयन्तां दक्षिणायां दिशिमासाः पितरो मार्जयन्तां ऋषिगृहा पटवो मार्जयन्तां द्वितीयेच्छां दिश्यापवोषधयो वनस्पतयो मार्जयन्तां ऊर्ध्वायां दिशयज्ञसंवत्सरो यज्ञपतिर्मार्जयन्तां समुद्रं प्रहिणोमि स्वाम्योऽपि गच्छत अच्छिद्रप्रजया भोजासं मा परासे चिमत्पजाः भूर्भुवश्वो भूर्भुवश्वो भूर्भुवश्वः सर्वत्र प्रोक्षिके सर्वत्र परिशुद्धयेत् स्थलं पवित्रीकृत्यकम् द शिवाचार्यस् आर् नौ पर्फार्मिङ्ग् दि पुण्याः वचनं विच् इस् क्लेन्सिङ्ग् आफ् दि इन्नर् एण्ड् दि औटर् स्पेस् बिफोर् इन्वोकिङ्ग् दि डिवैन् इन् टु द स्पेस् अत्र पूर्वं करण्यासं विधाचे पूर्वकुम्भकरेचकक्रमेण प्राणायामत्रयं कृत्वा प्राणायामं तावत् कुड्यावेट्विदगेहमद्यगलिते वट्टादिगच्छासने स्वस्थप्राकृजपूर्वकारकलको लग्ने द्विजोरे च चेत् नाडीशुद्धिषु मन्दमन्दमुदरं सम्पूरजे त्वामतः सेन्दोर्बाह्यसमीरणेन विहरैः तालैक्रमात् कुम्भकम् संहारमुद्रयादाजे ब्रह्मादिकारणत्यागक्रमेण एकेनोद्घातेन आत्मने नमः भोग्यकर्मभोगार्थं द्वादशान्तेष्वे संयोजयेत् पादः पूर्वकपूर्वार्धेन भोम् ह्लां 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 निवृत्तिकलाय हं फट् इतिवितं संशोध्य ॐ ह्रीं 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 प्रतिष्ठाकलाय हं फट् इति अब्धत्वं संशोध्य ॐ रुं रुं विद्याकलाय हं फट् इति तेजस्तत्वं संशोध्य ह्रीं ह्रीं शान्तिकलाय हं फट् इति वायुत्वं संशोध्य हौं शान्त्यतीतकलाय हं फट् आकाशत्वं संशोध्ये अनित्यत्व व्यापकत्व शुद्धत्वादियुक्त स्वरूपं विमुच्य नित्यत्वे व्यापकत्वे शुद्धत्वादियुक्त परमाकाशापि भूतस्वरूपं भावयेत् अङ्गन्यासं कुर्यात्
ओमकम स्फुरत तरगागारम ईश्वरं ध्यात्वा भूतजामिति प्रार्थ्य लब्धानुग्नः स्थानशुद्धिम् आचरेत् तालत्रयं दत्त्वा चोटिकापि हे दत्तस्थानात् विज्ञानुच्चाट्य परिदोज्ज्वलदग्निवर्ण वज्रप्राकारं कवचेन दक्षिणदर्जनी भ्रमणेन परिगात्रयं च सञ्जन्त्या येन मुद्रया वो महामहों शक्तदेवो षट् जालमूर्धता उद्भाव्य सर्वजगद्रक्षां भावयेत् ॐ पृथिवीमूर्तये नमः विशेष अर्घ्यं परिगल्प्य अपहाक्षीरकुसाग्राणि स्तण्डुला सुमनाशिला योट्टाङ्गमिति प्रोक्तः जपे सिद्धार्थकैः सह आसनमूर्ति ब्रह्मपञ्चक विद्यादेह नेत्रमूलाङ्गैः पुनर्मूलेन च सम्पूज्य संहितया अभिमन्त्रय अस्त्रेण संरक्ष कवचेनाभुङ्क्त धेनुमुद्रां च प्रदर्श्य तद्रेण स्वात्मानं पूजोपकरणं जातं च अस्त्रेण संप्रोक्ष्य स्वासनेव महां शिवासनाद नमः शिवमूर्तये नमः चन्दनेन ललाटे तिलकं कृत्वा शिरसि पुष्पं दद्यात् इत्थम् आत्मपूजां विधाय पूजा विरुद्ध मौनमास्ताजे मंत्रा नैरस्वदीर्घ पृथक्रमेण ओंकारादि नमोन्तानुच्चार्य सिद्धिं कुर्यात् दक्षिणहस्तदले वामाङ्गुष्ठेन कन्धलेभित मध्ये त्रिकोणमालिक्ये मध्ये प्रणवं लिखित्वा आसनमूर्तिं विन्यस्य अङ्गुष्ठादिकनिष्ठान्तम् ईशानादि ब्रह्मभञ्जकं विन्यस्य नेत्रन्यासो विधाजे कनिष्ठादिषु हृदयादि मन्त्रान् विन्यस्य मूलेन शिवम् आवाह्य परमैकृत्यञ्जलिं बद्ध्वा ज्योति अर्घ्यं दत्त्वा सशिरस्य निरोप्य ब्रह्मरन्ध्रप्रविष्टेन तेजदाभाख्याभ्यन्तरं तव प्रलमावधूर्ये प्रत्योजगन्द्रं संभाव्ये सिवोहं सिवोहं सिवोहमिति भावजेत् त्रिनेत्रं चतुर्बाहुम् अव्यक्तो मार्धविग्रहम् अन्तर्गतलाटाक्षम् अन्तर्गजबुधध्वजम् अन्तर्गतपराशक्तिं वन्दे देशकविग्रहम् अयं मे अस्तु भगवान् अयं मे भगवत्तरः अजं मे ए विश्वभे एष जोजकुं शिवाभिमर्शनः मर्चयित्वातु तद्देवम् आत्मभावना पुरामूर्तिस्वरूपं भावजेत् वस्त्रमकुटादिभिलङ्कृत्य श्रीमत्पञ्जऋषीन्द्रगोत्रधनुजानि पञ्जाननिर्दीक्षितानि लिङ्गाग्निशिवसूर्यकोशकलशस्वात्मार्चना भूषणानि शैवाचार्यवराणि सदा पशुपतिं कालत्रये अर्चितानि सद्भक्तान् शिवमानसानिर्दि भजे शैवागमोद्धारकानि विशेषार्घ्यजलेन यागेषु कुम्भमस्तमन्त्रेण सम्प्रोक्ष्य अधपूर्वशिलासीनां क्षीरोदसितविग्रहा मौलोबीजां गुराकानां व्रदां भयप्रदां सुन्दरां शक्तिं क्रियामाधाररूपिणीं ॐ ह्रीं आधारशक्तये नमः ॐ अनन्ताय नमः ॐ वासुकिरे नमः ॐ तक्षकाय नमः ॐ कार्कोटकाय नमः ॐ शङ्खपालाय नमः ॐ गुलिकाय नमः ॐ पद्माय नमः ॐ महापद्माय नमः अनन्तासनं पूज्य तदुपरि सिंहासने ॐ धर्माय नमः ॐ ज्ञानाय नमः ॐ वैराग्याय नमः ओम हा पद्माद नमः ओम अज्ञानाद नमः ओम ज्ञानाद नमः ओम वैराग्याद नमः ओम ऐश्वर्याद नमः ओम राजसाद नमः ओम तमसाद नमः ओम साध्वीकाद नमः ओम सिंहासनाद नमः ओम कृतयुगाद नमः ओम त्रेतायुगाद नमः ओम द्वापरयुगाद नमः ओम कलियुगाद नमः ओम अव्यक्ताद नमः ओम नेताजे नमः ओम कालाद नमः ओम कालाजी नमः ओम केशवाद नमः ओम दशदनाद नमः ओम ऊर्ध्वच्छदनाद नमः ओम योगासनाद नमः ओम गंधाद नमः ओम बीजाद नमः ओम अंकुराद नमः ओम कलाद नमः ओम गड्डकेभ्यो नमः ओम केशरेभ्यो नमः ओम नेताजी नमः ओम बीजेभ्यो ూర్వాదీశాంతలగేఠరేషుమహామాజీ నమః ఓం హాం రౌద్రీ నమః కాళ్యే నమః ఓం హాం కల్పికరణే నమః రవిగరణే నమః ఓం హాం బలప్రమథన్నే నమః సర్వభూతమన్నే నమః అన్ని గాయామీశమనోన్మన్నే నమః అనాగ్రవర్తి సూర్యమండలాద నమః ఓం హాం బ్రహ్మణే నమః సోమండలాద నమః హాం నవే నమః ఓం హాం అన్నిమండలాద నమః రుద్రాద నమః సంకండలాద నమః ఈశ్వరాద నమః విపలాసనాద నమః విపలాసన స్వరూపేవో హాం ఓం శివాసనాద నమః హాం ఓం శివమూర్తదే నమః న్యాసాదగం విన్యస్య ూర్ధ్వక్ర్యాజ నమః వక్త్రే ఓం నివృత్తి కళాధీర మహా
पादजोः विन्यस्य पुष्पैरञ्जनिमा पूर्य ध्यानं कुर्यात् इन्दुनिभ पञ्चमुखस्तदसयुक्तं शूलवरटङ्कमसि वज्रम भजं स्यात् पाशवरदाङ्गुसमनिद्वहनवामे श्वेतकमलासन सदाशिवस्वरूपं सञ्चिन्त्य मूर्तिरिपशक्तिमात्र विजृम्भणं बागारोप मध्येन भवने कुम्भदां त्यजेत् इत्यादि हाजरमहौं नेत्रेभ्यो नमः मन्त्रेणावाक्ष्या वामदेवेन पद्मासनेन संस्थाप्येण सन्निधाप्य तद्वृषेण निरुध्येन मुद्रां च प्रदर्श्य दत्त्वा स्वामिन् सर्वजगन्नाथ यावत् पूजा वसानगम प्रीतिभावेन कुम्भेस्मिन् सन्निधिर्भवा सुप्रीतो भवे सुप्रसन्नो भवे वरदो भवे स्वामिन्ने प्रसीद प्रसीद विज्ञाप्य स्वागतार्घ्यं दत्त्वा हृदयाग्रान्तस्थानेषु हृदयादि मन्त्रान् विन्यस्य मूलेन ऐक्यं विभाव्य अस्त्रेण संरक्ष्य कवचेन अवगुण्ठ्य मूलेन धेनुमुद्रां पञ्चमुखी मुद्रां नमस्कार मुद्रां प्रदर्श्य सहृदा नमोन्द मूलेन पदयोः पाद्यं मूलेन भुगे आदवनत्रयं स्वाहान्त मूलेन अर्घ्यं दत्त्वा व्यङ्गोर्वर्धन निर्मर्जनादि स्वपनाङ्गानि विभाव्य चन्दनाक्ष दूर्वा पुष्प हेम गोपी दे मेघलोपवीत विचित्र वस्त्राणि कुंडलाद्याभरणानि मनसा भक्त्या च निवेद्य ओमात्मद्वाज नमः शिवा जय नमः शिवा नमः शिवद्वाज नमः ओमां शिवा जय नमः अस्त्रेण घण्टां त्रिसन्ताड्य मनोरथ मुद्रां प्रदर्श्य वयान्तं सम्पूज्य अष्टभिः संस्कारी संस्कृत्य ब्रह्म नाम पूजयते धेनु पद्मे त्रिशूले मगरे सृगाख्याः अङ्गा नमस्कार मुद्राञ्च प्रदर्श्य प्रथमावरणेन शिवाद नमः सार्धमैकत्वं भावयेति द्वितीयावरणे वो महामनन्दा जनमः सूक्ष्माद नमः शिवोत्तमा जनमः नेत्राद नमः एकरुद्रा जनमः मूर्तरे नमः श्रीकण्ठा जनमः शिखण्डिने नमः तृतीयावरणे वो महानन्दिने नमः महाकालाद नमः महाभृङ्गिने नमः नारकाद नमः महावृषभा जनमः महादेवि नमः चण्डेश्वराद नमः तृतीयावरणे वो महामिन्द्रा जनमः महाम्यमा जनमः महामरुणा जनमः महाकुबेरा जनमः महाब्रह्मणे नमः पञ्चमावरणे वो महामज्रा जनमः महादण्डा जनमः महापाशा जनमः महां गदाजी नमः पद्मा जनमः यदेषां पञ्चासन पञ्चावरणसहिताय साङ्गाजे सायुधा शक्तिप्रिय सर्पालङ्कारपूरिताय ओम हां ओम शिवाय नमः अस्मिन् कुम्भे स्थिरावोषन् नमः मूलमन्त्रेण आवाक्य आवाहनाद् रुद्रां प्रदस्य अर्घ्यं दत्त्वा देवी कुम्भमस्त्रेण संप्रोक्ष्य उमरे मनन्दासन जनमः योगासन जनमः विमलासन जनमः ओमां देव्यासन जनमः ओम ईशान मूर्तये उमाजी नमः गौरदेवगाजी नमः सद्योमूर्तम्बिकाजी नमः सिन्दूराभां दृणेत्रां अमृतकलधरां शेखरीं रक्तवस्त्रां पीनोत्तुङ्गप्रवृत्तस्तनभरणमितां यौवनारम्भरूढां नानालङ्कारयुक्तां सारसिजनिलजां बीजसङ्क्रान्तमूर्तिं देवीं पाशां कुशाढ्याम् अभयवरकरां विश्वयोनिं नमामि संचिन्त्य मूर्तिशक्तिमात्र विजृम्भणं बागारोपध्येन भवने कुम्भदां त्यजेत् उमरि विद्याधि हाजमानेन्द्रेभ्यो नमः निधक्षत्येकपदे द्विपदीशा चतुष्पदे अष्टापदे नवपदे बभूषि सहस्राक्षरापरमे व्योमन् ह्रीं श्रीं देवी नमः मूलमन्त्रेण आवाक्ष आवाहनादि मुद्रान्तं पदस्य अर्घ्यं दत्त्वा देवी सर्वजगन्माते यावत् पूजा वसानगम प्रतिभावेन कुम्भेस्मिन् सन्निधिर्भवा सुप्रीता भवे सुप्रसन्ना भवे वरदा भवे देवी प्रसीद प्रसीद विज्ञाप्य आगतार्घ्यं दत्त्वा हृदयाग्रान्तस्थानेषु मन्त्रान् विन्यस्य मूलेन ऐकत्वं विधाय अस्त्रेण संरक्ष्य कवचेन अवगुण्ठ्य मूलेन धेनुमुद्रां योनिमुद्रां नमस्कार मुद्रां प्रदर्श्य आद्या चमनार्घ्याणि दत्त्वा अर्घ्योदय मुद्रा संस्थाप्य चन्दनाक्षत श्रीपत्रे श्रीकुङ्कुमे मेकलोपवीत कुण्डलाध्याभरणानि विचित्र वस्त्राणि मनसा भक्त्या च निवेद्य तत्त्वत्रयाधिपायै ॐ ह्रीं देव्यै नमः लयाङ्गं सम्पूज्य भोगाङ्गपूजार्थं प्रार्थ्य नमः वाग्यर्घ्यं दत्त्वा प्रथमावरणदेवताभ्यो नमः
अर्घ्यं दत्वा द्वितीयावरणे ॐ ह्रीं वामादिभ्यो नमः तृतीयावरणे ॐ ह्रीं मध्वन्यादिभ्यो नमः तुरीयावरणे ॐ ह्रीं सच्यादिभ्यो नमः पञ्चमावरणे ॐ ह्रीं खड्गादिभ्यो नमः वाक्यमुद्रां प्रदस्य अर्घ्यं दत्वा रक्षासूत्रम् अस्त्रमन्त्रेण सम्प्रोक्ष्य The Shivacharyas just performed the Kalasha Puja, which is invoking Lord Chandreshwara and Devi Meenakshi into the Kalashas, which are pots with water with coconut on the top, by invoking the energy of Devi Meenakshi and Lord Chandreshwara into the Kalashas. Till the end of this ritual, they will be worshipped as the divine themselves. And then the water from the kalashas will be transferred, the energy from the kalashas will be transferred into the homakunda, and the fire ritual is to start soon. Raksha sutram astramandrene samprokshya sinavuncha om ananta dharma dharma jarmaha dharmaha viragya om ishurya mahatma jarmaha om ananta dhatta nagasana jarmaha dhatta nagamurtade namaha ekamukam dunetram cha sarva bharana bhushitam bhayam varado vedam anantakya swarupakam namo astu sarvebhyo ekeche prithivi mano antarikshaye divitebhyo sarvebhyo namaha anantadi ashta nagebhyo namaha lena vakye namaskar mudram pradasye अर्घ्यं दत्वा ॐ अनन्दा जरमः वासुकिने नमः दक्षगा जरमः कोटगा नमः शङ्खपादा जरमः महापद्मा जरमः अनन्दादि अष्टनागेभ्यो नमः अवाक्यर्घ्यं दत्वा धूपदीपो दत्वा वेदिकाजां रक्षासूत्राणि धूपत्वा ॐ दशाङ्गं कुलं धूपं सुगन्धं च मनोहरम् अग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यता मधुरक्तमुदोषधिमधुमत्पार्थिवकम्रजःमधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागमस्तु सूर्यः माद्वीर्गावो भवन्तु नः मधु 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 नालिकेरकण्डध्वज कदलीफलताम्बूल एतत् सर्वं महानिवेद्यं निवेदयामि ॐ पर्याप्त्या आनन्दराजा सर्वस्तोमो रात्रवुत्तमः हर्भवदर्वस्याप्ते सर्वसृद्धि सर्वमेव तेनाप्नोति सर्वं वन्ध्यति ईशान सर्वविद्यानाम् ईश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्म शिवो मे अस्तु सदा शिवोम् गणाम्बिकाजी विद्महे महातपाजी धीमहि प्रचोदयात् अनन्दादि अष्टनागेभ्यो नमः कर्पूरज्योति रक्षां दर्शयित्वा निराजनानन्दरमाजमणीयं समर्प्य मूलमन्त्रं यावत्सङ्ख्या जप्त्वा गुह्यादिगुह्यगात्रत्वं गृहाणास्मत्कृतं जपम् सिद्धिर्भवतु मे देव तत्प्रसादात् महेश्वरा महेश्वरस्य वरदहस्ते समर्प्य रक्षासूत्रम् अभिमन्त्रय ॐ अग्निमीले पुरोहितं यज्ञस्य देवं मृत्युजम् होतारं रत्नधातमम् इषेत्वोर्जेत्वा वाजवस्थो वाजवस्थ देवो वस्य विदा प्रार्पयतु श्रेष्ठतमा जगर्मणे आजाहि वीतजे गृणानो हव्यदातजे निहोता तत्सि बर्हिषि देवैरभिट्टजापो भवन्तु वीतजे शय्योरभिश्रवन्तुनः गृणस्वपासप्रसिदन्य पृथ्वी याहिराजे वाम वागुम्बिभेन त्रिष्वीमनुप्रसिदिन्द्रो नानोस्तास विद्य राक्षसस्तभिट्टैः जातवेद सेवाम सोमराती यदो निदेद सनः परशतति दुर्गान् विश्वा नावेव सिन्धुं दुरिता दग्नि हिरण्यवर्णा मरणीं सुवर्णरज दस्रजाम् षण्मजी लक्ष्मीं जातवेदो महावह ॐ नमो ब्रह्मणे नमोऽस्त्वग्नदे नमः पृथिव्ये नमोऽषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमोऽस्त्वग्नदे नमः पृथिव्ये नमोऽषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि ॐ नमो ब्रह्मणे नमोऽस्त्वग्नदे नमः पृथिव्ये नमोऽषधेभ्यः नमो वाचे नमो वाचस्पतये नमो विष्णवे बृहते करोमि रक्षासूत्रं भस्मना त्रिरुर्ध्वं विलोक्य उरुमारुकमिव बन्धनान् मृत्योर्मुक्षी यमामृतात् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्षा
The participants can wear the garland on themselves and please be seated. Please wear your garland on yourself. And please, we're sitting on the seat are enacting as Devi Meenakshi and Lord Sundareshwara, and will be performing the divine marriage on behalf of Lord Sundareshwara and Devi Meenakshi. Now we are seeing the Raksha Bandhanam, which is the tying of the thread, and praying that this function, this ceremony should happen without any hindrance, without any doshas. So praying and tying the Raksha Bandhan on the wrists of the bride and the bridegroom. ओम बृहत्सामक्षद्रपद्वृद्धवृत्तियं दृष्टभोजसुमिदमुग्रवीरम् इन्द्रस्तोमेरमञ्चदशेन मध्यमिदं वादेन सगरेण रक्ष विश्वेत्ता देशवानेषु प्रभाच्छाया जगर्था मघवन्निन्द्रसुन्दते पारावगं यत्पूरुषं भृतं वश्वमावृणो सरभाज ऋषि बन्धवे श्वेता देशवानेषु प्रवाच्याया जगर्था मघवन्निन्दुसुन्वदे पारावगं यत्पूरुषं भृतं वश्वमावृणो सरभाज ऋषि बन्धवे वृद्धवृत्तियं दृष्टभोजसुमिदमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वादेन सगरेण रक्ष संप्रोक्ष महामनन्ताय नमः महाधर्माय नमः उमाज्ञानाय नमः विराज्ञाय नमः महाविशुद्ध्याय नमः नमः पद्मवद्धे महासुन्दरेश्वरपरशिवासनाय महासुन्दरेश्वरपरशिवमूर्तये नमः सुन्दरेश्वरपरशिवाय नमः सम्पूज्य अर्घ्यं दत्त्वा रक्षां बन्धयेत् ॐ त्र्यम्बकं यजामहे सुगन्धं मूर्तिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् सामक्षद्रभृद्धवृत्नियं दृष्टभौजस्वभिदमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वादेन सगरेण रक्ष विश्वेत्ता देशवानेषु प्रवाच्याया जगर्ता मघवन्निन्दसुन्वदे यत्पूरसंभृतं सरभाज ऋषि बन्धवे देवीमसेन संप्रोक्ष्य ॐ ह्रीं अनन्ताय नमः ह्रीं धर्माय नमः विराज्ञाय नमः विशुद्ध्याय नमः पद्माय नमः ॐ ह्रीं मीनाक्षम्बिकासनाय नमः मीनाक्षम्बिकामूर्तये नमः ॐ ह्रीं मीनाक्षम्बिकायै नमः अर्घ्यं दत्त्वा रक्षां बन्धयेत् ॐ विश्वेत्ता देशवानेषु प्रभाच्याया जगर्था मघवन्निन्दसुन्वदे आरावगं यत्पूरुषं भृतं वश्वमावृणो सरभाज ऋषि बन्धवे त्र्यम्बकं यजामहे सुगन्धिं मुक्तिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् श्रेण संप्रोक्ष मीनाक्षम्बिकामूर्तये नमः अर्घ्यं दत्त्वा रक्षां बन्धयेत् ॐ विश्वेत्ता देशवानेषु प्रभाच्याया जगर्था मघवन्निन्द्रसंवदे पारामगं यत्पूरुषं भृतं वश्वमावृणो सरभाज ऋषि बन्धवे यजामहे सुगन्धिं मुक्तिवर्धनम् उर्वारुकमिबन्धनान् मृत्योर्मुक्षीयमामृतात् रक्षाबन्धन शुभमुहूर्तोऽस्तु भवन्तो महान्तोऽनुगृह्णन्तु रक्षाबन्धन शुभमुहूर्तोऽस्तु
सुप्रतिष्ठितमस्तु सर्वस्याप्ते सर्वस्य चित्ते सर्वमेव तेनाप्नोति सर्वं धयति नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः सलिलानितक्षत्येकपदे द्विपदेशा चतुष्पदे अष्टापदे नवपदे बभूभुषे सहस्राक्षरा परमे व्यो मन्ने देवदेव जगन्नाथ जगदानंदकारणे अग्निकार्य प्रवर्तोहम अनुज्ञां देहि मे प्रभो अनुज्ञां प्रार्थ्य Thank you.
ॐ गणानान्त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आन शृण्वन्नोदभिस्सीदसादनम् ॐ परिणो रुद्रस्य हेतुर्वृणक्परिपेदसदुर्मतिरघाजो अवस्थिरामगवद्धस्तनुष्वमेद्भस्तोकाजतनजाजमृडजा सहस्रदङ्गर्तसदयुवानं मृगन्न भीममुपहर्तृमुग्रम् मृडा चरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव बन्धुसेनाः मेरुर्तमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधन्विता जगृत्तिम्बसानाचरभिनाकं विप्रदागहि अर्हन् विपरिशिसा जगानिधन्व अर्हन्निष्कञ्जतं विश्वरूपम् अर्हन्निदन्तदसे विश्वमभवम् नवावोचीयोरुद्धत्वदस्ति त्वमग्ने रुद्रोऽसुरो महो दिवस्तकं सद्भवमारुतं वृक्षयीशुषे त्वं वातेरुणैर्यासङ्गजस्त्वं भूषाभिधपासिनुत्मनाः आभो राजानमध्वरस्य रुद्रगं होदारकं सत्ययधकुं रोदस्योः अग्निं पुरातनजित्नोरसिद्धाध्यरण्यरूपमसेघ्नोद्धम् विष्णोर्नुगं वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागं सुजोऽस्कभाजदुत्तरगं सदस्तं चक्रमास्त्रे दोरुगायः तदस्य प्रयमभिपातोऽस्याम् न रोजत्र देवयवो मदन्ति गुरुक्रमस्य स हि बन्धुरुद्धा विष्णो पदे परमे मध्वमुत्सहात् प्रदद्विष्णुस्तपदे वीर्याय मृगो न भीमकुचरोगिरिट्टाः यस्योरुषद्वृषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा परोमात्रया तनुवार्धान न ते महिष्वमन्वश्नुवन्ति भेदे विद्वरजसि पृथिव्या विष्णो देवत्वं परमस्य वित्से सुचक्रमे पृथिवीमेष येता क्षेत्राय विष्णुर्मनुषेतस्यन् दुवासो अस्य गीरजोजना सह पुरुक्षतिकं सृजनिमाचकार त्रिदेवः पृथिवीमेष येता विचक्रमे सदच्छ संमहित्वा प्रविष्णुरस्तसमसस्तवीयान् केशग्युक्ष्यस्य स्थविरस्य नाम ब्रह्मज्ञानं प्रथमं पुरस्ताद्विषीमतः सुरुजो मे नावः सबुद्धयापमास्य विष्टा सदस्थयोर्मसदस्थ विवाह पिताभिराजा मृढभोरजीना अन्तरिक्षं विश्वरूपाभिवेश तमर्कैरभ्यसन्ति वत्सं ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवान जनयते ब्रह्मविश्वमिदं जगति ब्रह्मणः क्षत्रन्निर्मितं ब्रह्मब्राह्मणात्मनाः अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगति ब्रह्मैव भूतानां ज्येष्ठं तेन कोऽर्हति स्पर्धितुं ब्रह्मं देवास्त्रयस्त्रयं सदे ब्रह्मण्यन्द्रप्रजापते ब्रह्मणः विश्वाभूतानि नावेवान्तः समाहिता चतस्रासा प्रचरन्त्वग्नयः किमण्णायज्ञर्ण गदं प्रजानन् घृतं मण्वर्णजरगुं सुवीरं ब्रह्मसमिद्भवत्याहुदीनां सर्णो मित्रः संवरुणः सर्णो भवत्पर्यमा सर्णजिन्द्रो बृहस्पतिः सर्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वाजो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः सन्नो मित्रः संवरुणः सर्णो भवत्पर्यमा सर्ण इन्द्रो बृहस्पतिः सर्णो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो
त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिशं हृदमवादिशं सत्यमवादिशं तन्मामावीद तद्वक्तारमावीद आवीन्माम् आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचे याचोदिता याचानुदिता तस्यै वाचे नमो नमो वाच नमो वाचस्पतये नमर्षिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः परा दुर्माहमृषीन्मन्त्र मन्त्रपतीन् पराजां वैश्वदेवीं वाचमुद्यासगुं शिवामदस्तान् जुष्टान् देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदं जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्माहमिदमुपस्तरणमुपस्तरणं मे प्रजाजे पशूनां भूयादुपस्तरणमहं प्रजाजे पशूना भूयासं प्राणापानौ मृत्योर्मापादं प्राणापानौ मामाहाजष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीन् वाचमुद्यासगुं शुश्रूषेण्याहं मनुष्येभ्यस्तं मादे अवन्तु शोभाजी पितरो नु मदन्तु ॐ शान्ति शान्ति शान्तिः तच्छञ्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतदे देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः भूर्तं जिगातु भेषजम् सन्नोऽस्त्वद्विपदे सञ्चतुष्पदे ॐ शान्तिः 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 ॐ जातवेदसे सुनवाम सोममराधि यतो निदहाद्वेदः सनः परिषदति दुर्गान् विश्वानां सिन्धन्दुरिदाद्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु तुष्टाम् दुर्गान् देवी गुं शरणमहं प्रभत् सुतरसितरसे नमः अग्ने त्वं पारजानं यो अस्मान् स्वस्तिभिरति दुर्गान् विश्वाः भूश्च पृथ्वी बहुला न भुर्वे भवा दोकाजतनजादृशयोः विश्वानिनो दुर्गः जातवेदस्य अग्ने अत्र मन्मनसा गृणानोऽस्माकं प्रतनाचिदगुं सहमानमुग्रमग्निगुं हुवेम परम सदस्तात् सनं परशदति दुर्गान् विश्वा क्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषि गमीभ्योऽध्वनेषु शनाच्छो दानव्यत्सदत्से स्वाञ्छाग्ने तनवं विप्रजस्वास्त्वभ्यञ्जसौ भगवाजदस्वा गोभिरजुष्टमजिजोऽनुषिक्तं तवेन्द्रविष्णोरुणुसंसरेम नागस्य वृष्ठमभिसंवसा नो वैष्णवी लोकयमादयन्ताम् कात्याजना च विद्महे कन्यकुमारि धीमहि तन्नो दुर्गि प्रचोदयात् हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मये लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देदं गामश्वं पुरुषानहम् अश्वपूर्वामृतमद्यामस्तिनः प्रबोधिनी श्रियं देवीमुपह्वदे श्रीर्मा देवीर्जुषदा मां सोऽस्मिदां हिरण्यप्राकारामाद्रां ज्वलन्तीं तृप्तां तर्पयन्ति पद्मे स्थितां पद्मवर्णान्तामिहो बह्वजे श्रियम्
चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवदुष्टामुदारा तां पद्मिनीं हें शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा न दन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपेजुमान् देव सख कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं दधातु मे शुद्धिवासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूदिमसमृद्धिं च सर्वान् निर्मृतमे गृहात् गन्धद्वारान् दुराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीकुं सर्वभूतानां तामिहो बह्वजे श्रियं मनसः काममागूतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य महेश्वरीश्रयतां यशः कर्दमेन प्रजा भूतामयि सम्भव कर्दम श्रियं वासज मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चिक्लेजव समे गृहे निच देवीं मातरग्श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मये लक्ष्मीं जातवेदो मावह आर्द्रायः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मये लक्ष्मीं जातवेदो मावह तां मावह जातवेदो लक्ष्मीमनवगामिनीम् यस्यां हिरण्यं प्रभूतङ्गाभूदास्योष्वान्निन्देयं पुरुषानहं यशुचिः प्रजतो भूत्वा तुहुयादाजमन्वहं सूक्तं पञ्चदशस्रं च श्रीकामस्य ततं जपेत् पद्मानने पद्मगुरु पद्माक्षी पद्मसम्भवे तन्मे भजसि पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदाजी गोधाजी धनदाजी महाधने धनं मे दुषदां देवी सर्वकामांश्च देहि मे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदलायताक्षी विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व पुत्रपौत्रधनं धान्यं हस्तस्वादिगवेरथम् प्रजानां भवसि माता आयुष्मन्दं करोतु मे धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्तु ते वैन तेजसोमं विपसोमं विपदुवृत्रः सोमं धनस्य सोमिनो मह्यं दधातु सोमिनः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन् जगत पुण्यानां भक्तानां श्रीसूक्तं जपेत् सरसिजनिलये सरोजहस्ते धवलधर सुखगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभू प्रसीद मह्यं विष्णुपत्नीं क्षमां देवीं माधवीं माधवप्रिया लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्रीर्वर्चस्वमायुष्यमारोग्याविधात् शोभमानं महीयते धान्यं धनं पशुं बहुपुत्रलाभं सदसंवत्सरं दीर्घमायुः मेधा देवी दुषमाना नागाद्विश्वासी भद्रा सुमनस्यमाना त्वया जुष्टा जुषमाना दुरुक्तान् बृहद्वदेव विदधे सुवीराः त्वया जुष्टऋषिर्भवद् देवि त्वया ब्रह्मागतश्रीहृतत्वया त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे मेधां महीन्द्रो दधातु मेधां देवी सरस्वती मेधां मे अश्विना उभावा दत्तां पुष्करस्रजा अप्सराशु चजा मेधा गन्धर्वेषु चजन्मनः देवीं मेधा सरस्वती सामां मे सुरभिर्जुषदा गुस्वाहा आमां मेधा सुरभिर्विश्वरूपा हिरण्यवर् जगति जगम्या ऊर्जस्वती पयसा बिन्वमाना सामां मेधा सुप्रतीका दुषन्ता
मजि मेधा मजि प्रजा मह्यग्निस्तेजो दधा मजि मेधा मजि प्रजा मजीन्द्रजिंद्रियं दधा मजि मेधा मजि प्रजा मजि सूर्यो भ्राजो दधा भूमिर्भूम्ना द्योर्वरिणान्तरिक्षं महित्वा उपस्ते ते देव्यतिदेग्निमन्नादमन्नाद्याजादधे आयङ्गो वृत्निरक्रमेरसनन्मातरं पुनः पितरञ्च प्रयन्सुवः त्रगुंसद्धामविराजति वाक्पदङ्गा च शुश्रुये सत्यस्य वहद्युभिः अस्य प्राणाधपानत्यन्तस्सरतिरोधना यक्षन्महिडस्सुवः यत्वा आग्रद्धपरोपमन्युना यदवर्त्या सुकल्पमग्ने तत्त वपुनस्तोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवी मनुदध्वसे आदित्या विश्वे तद्देवा वसवस्य समाभरन् मनोज्योतिर्जुषदामाज्यं विच्छिन्न यज्ञसमिमं दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवा इह मादयन्ता मेधिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी।